Sarvebhyo Namaskaraha. Welcome back to my channel. Since 8th verse, we have been learning about the unique virtues of Sri Rama. In 17th verse, few more virtues exist. Let's see. Sacha sarvagunopetah kausalyanandavardhanah samudra iva gambhirye dhairyena himavaniva. Padachedah. Saha cha sarvagunopetah कौसल्यानन्दवर्धनः समुद्रः इव गाम्भीर्ये धैर्येण हिमवान् इव. पदपरिचयः. सः तकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं. च इति अव्ययम्. सर्वगुणोपेतः अकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं. कौसल्यानन्दवर्धनः अकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं. गाम्भीर्ये अकारान्तः नपुंसकलिङ्गः सप्तमी विभक्तिः एकवचनं. धैर्येण अकारान्तः नपुंसकलिङ्गः तृतीया विभक्तिः एकवचनं. हिमवान् तकारान्तः पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं. इव इति अव्ययम्. व्याकरणांशाः. सर्वगुणोपेतः इति समस्तं पदम्. सर्वे च ते गुणाः सर्वगुणाः तैः सर्वगुणैः उपेतः सर्वगुणोपेतः. अत्र कर्मधारयसमासः तथा तृतीया तत्पुरुषसमासः. कौसल्यानन्दवर्धनः इत्यपि समस्तं पदम्. कौसल्याः आनन्दः कौसल्यानन्दः तस्य वर्धनः कौसल्यानन्दवर्धनः. षष्ठीतत्पुरुषसमासः. हिमवान् इत्यत्र मतुप् इति प्रत्ययः. हिमशब्दात् मतुप् इति प्रत्ययः कृतः. हिमम् अस्मिन् अस्ति इति हिमवान्. गाम्भीर्यम् अत्र श्यै इति प्रत्ययः. गम्भीरस्य भावः गाम्भीर्यम्. गम्भीरशब्दात् श्यै प्रत्ययः. समुद्रः इव समुद्र इव विसर्गसन्धिः. सः च स च विसर्गसन्धिः. खण्डान्वयः. सः रामः कीदृशः? सः रामः कौसल्यानन्दवर्धनः सर्वगुणोपेतः च अस्ति. रामः गाम्भीर्ये कीदृशः? रामः गाम्भीर्ये समुद्र इव. धैर्येण कः इव? धैर्येण हिमवान् इव. दण्डान्वयः. सः रामः सर्वगुणोपेतः कौसल्यानन्दवर्धनः च अस्ति. गाम्भीर्ये समुद्रः इव धैर्येण हिमवान् इव च अस्ति. अत्र अस्य श्लोकस्य उत्तरार्धे उपमालङ्कारद्वयं वर्तते. सः रामः गाम्भीर्ये समुद्रसदृशः धैर्ये हिमवत्सदृशः. गाम्भीर्यम् इति धर्मः रामसमुद्रयोः वर्तते. एवञ्च धैर्यम् इति धर्मः रामहिमवतोः वर्तते. यथा समुद्रः गम्भीरः तथा रामोऽपि. यथा हिमवान् धैर्यवान् तथा रामोऽपि. भावार्थः. सः रामः सर्वैः गुणैः युक्तः मातुः कौसल्याः आनन्दस्य वर्धनः गभीरतायां सागरसदृशः धैर्येण हिमालयसदृशः च वर्तते. अत्र श्रीरामस्य गुणविशेषाः सुन्दरतया वर्ण्यन्ते. अनेन ज्ञायते
श्रीरामः कियान् गुणसम्पन्नः इति. By this verse, we come to know how virtuous Sri Rama is. Let's see what will happen in next verse. To continue the journey of learning Sankshepa Ramayana, subscribe to my channel and click the bell icon.